देवो भानु शशीधरासुतो मतो गुरुभार्गव सूर्यनन्दनः राहुश्च केतुश्च परं नवग्रहाः कुर्वन्तु नः पूर्णमनोरथं सदा। उपेन्द्रः इन्द्रो वरुणो हुताशनस्त्रिविक्रमो भानुशकश्चतुर्भुजः गन्धर्वयक्षोरगसिद्धिचरणाः कुर्वन्तु वः पूर्णमनोरथं सदा। नलोदवीची सगरः पुरोरवाक् शाकुन्तलेयो भरतो धनञ्जयः रामत्रयं वेद्यफलीयं युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा। मनोर्मरीचि भृगुदक्षान्नारदः पराशरो व्यासवसिष्ठभार्गवः बालीके कुम्भोद्भव गर्गगोत्तमः कुर्वन्तु वः पूर्णमनोरथं सदा। ब्रह्मा सची सत्यपती च देवकी गौरी च लक्ष्मी च तुलसी च रुक्मणी कूर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा। गङ्गा च क्षिप्रा यमुना सरस्वती गोदावरी वेत्रवती च सदा नर्मदा सा चन्द्रभागा वरुणोद्वसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा। तुङ्गप्रभातो गुरुचक्रपुष्करं गया विमुक्ता बदरी वटेश्वरः केदार पम्पा सरसच्च निविशं कुर्वन्तु वः पूर्णमनोरथं सदा। शङ्खश्चतुर्वासितपत्रचामरं मणिः प्रदीपो वररत्नकाञ्चनम् सम्पूर्णकुम्भः सहुतो हुताशनः कुर्वन्तु वः पूर्णमनोरथं सदा। प्रयाणकाले यथैवा सुमङ्गले प्रभातकाले च देवाभिषेचने धर्मार्थकामाय जयाय वासितं व्यासेन कुर्यातु मनोरथं हि तत्। इति कृतो श्री मङ्गलस्तोत्रं सम्पूर्णम्।